श्रीमते रामानुजा श्रीनागकवचं नागराजस्य देवस्य कवच सर्वकामदं ऋषिस्य महादेवो गायत्री ईरितः ताराबीजं शिवशक्तिः क्रोधबीजास्तु कीलकः देवता नागराजास्तु पणामणि विराजितः सर्वकामार्थसिद्ध्यर्थे विनियोगप्रकीर्तितः अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तथा कार्कोटको नेत्रयुग्मं कपिलाकर्णयुग्मकं वक्षस्थलनागयक्ष बाहूकालभुजङ्गमः उदरं धृतराष्ट्रश्च ष्टकं मर्माङ्गेनास्तु पादावश्चातरो वशत वासुकी पातु मा प्रत्यये आग्नेयान्तु तनञ्जयः तक्षको दक्षिणे पातु नैऋत्यं शङ्कपालकः पाः पद्मप्रतिच्छन्तु वायुव्यं शङ्कनीलकः ान्यं नागभैरवः ऊर्ध्वं दस्तात् नागवेतालनायकः सदा सर्वत्र मां पातु नागलोकादिनायकात्